देवदेव महाबाहो भक्तानां सुखवर्धना केन सिद्धिं ददात्याशु कालित्रैलोक्यमोहना तन्मे वद दयाधारा साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदाविदां वरम्। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वपरात् परम् एष सिद्धिकरः सम्यक् किमतो कथयाम्यहम् महाकालमहं वन्दे सर्वसिद्धिप्रदायकम् देवदानवगन्धर्व किन्नरपरिसेवितम् कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्थावनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत् कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दसु विज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगप्रकीर्तिता ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कृपालकर्कृकावामे शूलं खड्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मस्थितिमणिमण्डितः ज्वलत्मावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतेतरतां तत्र कालिकां हृदयोपरि पेयं खद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेदेवं सर्वसिद्धिप्रजायते प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्र सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्र सर्वशास्त्रपरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकाल प्रसीदेवी पदद्वयं लज्जायुग्मं वह्निजाय स तु राजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेता सत्यं महाकविः गद्यपद्यमयी वाणी गङ्गा निर्गरिता तथा तस्य नाम तु देवेशी देवा गायन्ति भावुकः शक्तिबीजद्वयं दद्वा कूर्चं स्याद्ददनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दद्वा चटद्वयं ह्रीङ्कारपूर्वमुद्युत्वा वेदादिस्तदनन्तरं महाकालस्यन्तभागे स्वाहान्तमनुमुत्तमं धनं पुत्रं सदा पादो बन्धुधारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यां सर्वदुष्टघ्न पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनात् दैवी विघ्ननाशो यथा भवेत् सम्पूजका शुचिस्नाता भक्तियुक्ता समाहितः सर्वव्याधिविनुर्मुक्ता वैरिमध्ये विशेषतः महाभीमा सदा पातु सर्वस्थानवल्लभ
पार्श्वस्थितो देव सर्वदा पातु मे मुखे। पठनात् कालिका देवी पठेत् कवचमुत्तमम्। शृणुयाद्वाय प्रयत्नेन सदानन्दमयो भवेत्। श्रद्धया श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते। बिल्वमूले पठेत् यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः। कुमारीं पूजयित्वा तु यः पठेत् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते। दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्ता सर्वत्र प्रपठेन्नरः तत्र तत्र भयं तस्य भवत्येव संशयः। वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद् यस्तु तस्य सिद्धिकरे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। इति रुद्रयामले महातन्त्रे महाकालभैरवकवचं सम्पूर्णम्।